श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं द्विषष्टितमः सर्गः। मा देहं त्याक्षीत् गच्छेश्चान्यत् अन्यत्र धृत रामावतारो भगवान् सीतान्वेषणार्थं वानरान् प्रेषयिष्यति। तदात्र स्थित्वा तान् प्रति सीता प्रवृत्तिं निवेदयतस्ते पुनः पक्षप्ररोहः स्याद्। अहमपि रामदर्शनपर्यन्तमेव शरीरं दर्तास्मीति प्रणिधानदर्शिनी निशाकर मुनि उक्तं सम्पातितस् तान् कपीन् सन्दिशति। एवमुक्त्वा मुनिश्रेष्ठम् अरुदं वृषदुःखितः अथ ध्यात्वा मुहूर्तं च भगवानिदमब्रवीत्। पक्षौ च ते प्रपक्षौ च पुनरन्यौ भविष्यतः चक्षुषी चैव प्राणाश्च विक्रमश्च बलं च ते। पुराणे सुमहत्कार्यं भविष्यं हि मया श्रुतं दृष्टं मे तपसा चैव श्रुत्वा च विदितं मम। राजा दशरथो नाम कश्चिद् कश्चिद्दिक्ष्वाकुवर्धनः तस्य पुत्रो महातेज रामो नाम भविष्यति। अरण्यं च सह भ्रात्रा लक्ष्मणेन गमिष्यति। तस्मिन्नर्थे नियुक्तः सन्पित्रा सत्यपराक्रमः। नैऋतो रावणो नाम तस्य भार्यां हरिष्यति। राक्षसेन्द्रो जनस्थाने अवध्यः सुरदानवैः सा च कामैः प्रलोभ्यन्ति भक्ष्यैर्भोज्यैश्च मैथिली। न भोक्ष्यति महाभाग दुःखमग्न यशस्विनी। परमान्नं च वैदेह्या ज्ञात्वा दास्यति वासवः। यदन्नमृतप्रख्यं सुराणामपि दुर्लभं तदन्नं मैथिलीं प्राप्य विज्ञायेन्द्रामि दिवं त्विति। अग्रमुद्धृत्य रामाय भूतले निर्विपिष्यति निर्वपिष्यति। यदि जीवति मे भर्ता लक्ष्मणो वापि देवरः देवत्वं गच्छतो वापि तयोरन्नमिदं त्विति। येष्यन्ति प्रेषितास्तत्र रामदूता प्लवङ्गमाः आख्येया राममहिषी त्वया तेभ्यो विहङ्गम। सर्वथा तु न गन्तव्यम् ईदृशः क्व गमिष्यसि। देशकालौ प्रतीक्षस्व पक्षौ त्वं प्रतिपत्स्यसे। उत्सहेयमहं कर्तुम् अद्यैव त्वां सपक्षकम्। इहस्ततस्त्वं हि लोकानां हितं कार्यं करिष्यसि। त्वयापि खलु तत्कार्यं तयोश्च नृपपुत्रयोः ब्राह्मणानां गुरूणां च मुनीनां वासवस्य च। इच्छाम्यहमपि द्रष्टुं भ्रातरौ रामलक्ष्मणौ। नेच्छे चिरं धारयितुं प्राणान् स्त्यक्ष्ये कलेवरं। महर्षि त्वब्रवीदेवं दृष्टतत्त्वार्थदर्शनः। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे द्विषष्टितमः सर्गः।